सूर्योर्यमा भगत्पष्टा पूषार्कः सवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वमान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निर्रैन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं तत्र द्वापरस्य कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्त्रष्टा संवर्तको वह्नि सर्वलोकनमस्कृतः अनंत कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सूर्योर्यमा भगत्पष्टा पूषार्कः सवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इंद्रो विवस्वमान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निर्रैन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं तत्र द्वापरस्य कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्त्रष्टा संवर्तको वह्नि सर्वलोकनमस्कृतः अनंत कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं
देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामित तेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सूर्योर्यमा भगत्वष्टा पूषार्कः सवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो विवस्वमान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निर्रैन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं तत्र द्वापरस्य कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्त्रष्टा संवर्तको वह्नि सर्वलोकनमस्कृतः अनन्तकपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामित तेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सूर्योर्यमा भगत्वष्टा पूषार्कः सवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो विवस्वमान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निर्रैन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं तत्र द्वापरस्य कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्त्रष्टा संवर्तको वह्नि सर्वलोकनमस्कृतः अनन्तकपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता
मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सूर्योर्यमा भगत्पष्टा पूषार्कः सवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो विवस्वमान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निर्रैन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं तत्र द्वापरस्य कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोषुश्च जीमूतो जीवनोरिहा भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्त्रष्टा संवर्तको वह्नि सर्वलोकनमस्कृतः अनंत कपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा सूर्योर्यमा भगत्पष्टा पूषार्कः सवितारविः गभस्तिमानजः कालो मृत्युर्धाता प्रभाकरः पृथिव्यापश्च तेजश्च खं वायुश्च परायणं सोमो बृहस्पतिः शुक्रो बुधो अंगारक एव च इन्द्रो विवस्वमान् दीप्तांशुः शुचिः शौरिः शनैश्चरः ब्रह्मा विष्णुश्च रुद्रश्च स्कन्दो वरुणो यमः वैद्युतो जाठरश्चाग्निर्रैन्धस्तेजसां पतिः धर्मध्वजो वेदकर्ता वेदांगो वेदवाहनः कृतं तत्र द्वापरस्य कलिः सर्वमलाश्रयः कलाकाष्ठा मुहूर्ताश्च क्षपायामस्तया क्षणः संवत्सरकोऽस्वत्थः कालचक्रो विभावसुः पुरुषः शाश्वतो योगी व्यक्ताव्यक्तः सनातनः कालाध्यक्षः प्रजाध्यक्षो विश्वकर्मा तमोनुदः वरुणसागरोषुश्च जीमूतो जीवनोरिहा
भूताश्रयो भूतपतिः सर्वलोकनमस्कृतः स्त्रष्टा संवर्तको वह्नि सर्वलोकनमस्कृतः अनन्तकपिलो भानुः कामदः सर्वतोमुखः जयो विशालो वरदः सर्वधातुनिषेचिता मनः सुपर्णो भूतादिः शीघ्रगः प्राणधारकः धन्वन्तरिर्धूम्रकेतुरादिदेवोदितेः सुतः द्वादशात्मारविन्दाक्षः पिता माता पितामहः स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपम् देहकर्ता प्रसन्नात्मा विश्वात्मा विश्वतोमुखः चराचरात्मा सूक्ष्मात्मा मैत्रेय करुणान्वितः एतद्वै कीर्तनीयस्य सूर्यस्यामिततेजसः नामाष्टकशतकं चेदं प्रोक्तमेतत् स्वयंभुवा।